జై కామాక్షి మూక పంచసతి ఆర్య శతకం మొదటి శ్లోకం నుంచి. కారణపరచిద్రూపా కాంచీపురసీమ్ని కామపీఠగతా కాచన విహరతి కరుణా కాశ్మీరస్తభకకోమలాంఘలతా కంచన కాంచీతిలకం करधृतकोदण्डबाणसृनिपाशं कठिनस्तनभरनम्रं कैवल्यानन्दकन्दमवलम्बे चिन्तितफलपरिपोषणा चिन्तामणिरेव काञ्चिनिलया मे चिरतरसुचरितसुलभा चित्तं शिशिरयतु चित्सुधाधारा कुटिलकचं कठिनकुचं कुन्दस्मितकान्तिकुङ्कुमच्छायं कुरुते विहृतिं काञ्च्यां कुलपर्वतसर्वभौमसर्वस्वं पञ्चशरसहस्रबोधना परमाचार्येण दृष्टिपातेन काञ्चीसीम्नि कुमारी काचन मोहयति कामजेतारं परया काञ्चीपुरया पर्वतपर्याय पीनकुचभरया परतन्त्रवयमनया पंकजसब्रह्मचारिलोचनया ऐश्वर्यमिन्दुमौळेः ऐकात्म्यप्रकृतिकाञ्चिमध्यगतम् ऐन्दवकिशोरशेखरम् ऐधं पर्यञ्चकास्ति निगमानां श्रितकम्पासीमानं शिथिलितपरमशिवधैर्यमहिमानं कलये पाटलिमानं कंचन कञ्चुकितभुवनभूमानम् आदृतकाञ्चीनिलयाम् आध्यामारूढयौवनाटोपाम् आगमवतंसकलिकाम् आनन्दाद्वैतकन्दलीं वन्दे तुङ्गाभिरामकुचभरा शृङ्गारितमाश्रयामि काञ्चिगतं गङ्गाधरपरतन्त्रं शृङ्गाराद्वैततन्त्रसिद्धान्तम्. ఆర్య శతకం